बृहस्पतिकवचम् ध्यानम् तप्तकाञ्चनवर्णाभं चतुर्भुजसमन्वितं दण्डाक्षसूत्रहस्तं च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयाभूषं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजसुशोभितं मेरोः प्रदक्षिणं सम्यगाचरन्तं सुशोभनम् अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकामार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा। बृहस्पतिशिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः, नासां पातु सुराचार्यो जिह्वां मे वेदपारगः, मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः, करौ मे वरदः पातु वक्षो मे पातु गीष्पतिः, स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः, नाभिं पातु सुनीतिज्ञः कटिं मे पातु सर्वदः, ऊरु मे पातु पुण्यात्मा जङ्घे मे ज्ञानदः प्रभुः, पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः, यजिदं कवचं दिव्यं त्रिसन्ध्यं प्रपठेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत्, सर्वत्र पूज्यो भवति वाक्पतेश्च प्रसादतः। बृहस्पतिग्रहवन्दनं ध्यानम् बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः, लोकत्रयगुरुः श्रीमान् सर्वज्ञः सर्वकोविदः, ॐ भूर्भुवः सुवः बृहस्पतिग्रह इह आगच्छ आगच्छ, बृहस्पतिग्रहं कनकवर्णं कनकगन्धं कनकपुष्पं कनकमाल्याम्बरधरं कनकच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणम् उत्तराभिमुखं पद्मासनस्थं चतुर्भुजं दण्डाक्षमालाधारिणं सिन्धुद्वीपदेशाधिपम् आङ्गीरसगोत्रं सौम्यसंवत्सर द्वादश्यां धनिष्ठानक्षत्रे जातं धनुर्मीनराश्यधिपतिं गुरुवासरप्रयुक्तं किरीटिनं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टं भगवन्तं बृहस्पतिग्रहं प्रणमामि, अतिदेवता इन्द्रमरुत्वं प्रणमामि, प्रत्यधिदेवता ब्रह्माणं प्रणमामि, अतिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। श्री बृहस्पतिस्तोत्रम्। श्रीभगवानुवाच बृहस्पतिस्सुराचार्यो दयावान् शुभलक्षणः लोकत्रयगुरुः श्रीमान् सर्वज्ञः सर्वकोविदः सर्वेशः सर्वदाभीष्टः सर्वजित् सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता गुरुः पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः भूर्भुवस्वः प्रभुश्चैव भर्ता चैव महाबलः चतुर्विंशतिनामानि पुण्यानि नयतात्मना
नन्दकोपगृहासीन विष्णुना कीर्तितानि वै यः पठेत् प्रातरुत्थाय प्रयतस्सु समाहितः विपरीतोऽपि भगवान् प्रीतिः स्यात्तु बृहस्पतिः यः शृणोति गुरुस्तोत्रं चिरं जीवेन्न संशयः सहस्रगोदानफलं विष्णोर्वचनतो भवेत् बृहस्पतिकृता पीडा न कदाचित् भविष्यति इति विष्णुधर्मोत्तरे बृहस्पतिस्तोत्रं सम्पूर्णम्। बृहस्पतिकवचम् ध्यानम् तप्तकाञ्चनवर्णाभं चतुर्भुजसमन्वितं दण्डाक्षसूत्रहस्तं च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयाभूषं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजसुशोभितं मेरोः प्रदक्षिणं सम्यगाचरन्तं सुशोभनम् अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकामार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः नासां पातु सुराचार्यो जिह्वां मे वेदपारगः मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः करौ मे वरदः पातु वक्षो मे पातु गीष्पतिः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं पातु सुनीतिज्ञः कटिं मे पातु सर्वदः ऊरू मे पातु पुण्यात्मा जङ्घे मे ज्ञानदः प्रभुः पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः यजिदं कवचं दिव्यं त्रिसन्ध्यं प्रपटेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत् सर्वत्र पूज्यो भवति वाक्पतेश्च प्रसादतः बृहस्पतिग्रहवन्दनं ध्यानं बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः लोकत्रयगुरुः श्रीमान् सर्वज्ञः सर्वकोविदः ॐ भूर्भुवः सुवः बृहस्पतिग्रह इह आगच्छ आगच्छ बृहस्पतिग्रहं कनकवर्णं कनकगन्धं कनकपुष्पं कनकमाल्याम्बरधरं कनकच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणम् उत्तराभिमुखं पद्मासनस्थं चतुर्भुजं दण्डाक्षमालाधारिणं सिन्धुद्वीपदेशाधिपम् आङ्गीरसगोत्रं सौम्यसंवत्सर द्वादश्यां धनिष्ठानक्षत्रे जातं धनुर्मीनराश्यधिपतिं गुरुवासरप्रयुक्तं किरीटिनं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टं भगवन्तं बृहस्पतिग्रहं प्रणमामि अतिदेवता इन्द्रमरुत्वं प्रणमामि प्रत्यधिदेवता ब्रह्माणं प्रणमामि अतिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः।
श्रीबृहस्पतिस्तोत्रम्। श्रीभगवानुवाच बृहस्पतिस्सुराचार्यो दयावान् शुभलक्षणः लोकत्रयगुरुः श्रीमान् सर्वज्ञः सर्वकोविदः सर्वेशः सर्वदाभीष्टः सर्वजित् सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता गुरुः पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः भूर्भुवस्वः प्रभुश्चैव भर्ता चैव महाबलः चतुर्विंशतिनामानि पुण्यानि नियतात्मना नन्दकोपगृहासीन विष्णुना कीर्तितानि वै यः पठेत् प्रातरुत्थाय प्रयतः सुसमाहितः विपरीतोऽपि भगवान् प्रीतिः स्यात्तु बृहस्पतिः यः शृणोति गुरुस्तोत्रं चिरं जीवेन्न संशयः सहस्रगोदानफलं विष्णोर्वचनतो भवेत् बृहस्पतिकृता पीडा न कदाचित् भविष्यति। इति विष्णुधर्मोत्तरे बृहस्पतिस्तोत्रं सम्पूर्णम्। ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्। ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्। ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्। ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्।
ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्
गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्
सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम् ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं तं नमामि बृहस्पतिम्